आरम्भं करोतु महोदय। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। धन्यवादः महोदय। नमः सर्वेभ्यः। गुरुवासरे अहं पाठयितुं न अशक्तं, क्षम्यताम्। अहं जानामि केचन जनानां कृते अद्य आगन्तुं न शक्यं। ते मुद्रणं दृष्ट्वा पठन्ति इति आशये। प्रथमम् एका सूचना अस्ति। आर्षसेवाकेन्द्रद्वारा जनवरी मासस्य 24 दिन आरभ्य 26 पर्यन्तम् एकं कार्यक्रमम् अस्ति। रिट्रीट् इति तस्य नाम अस्ति। कोयम्बत्तूर् नगरे यः कोऽपि मेलितुम् इच्छन्ति सः वा सा तत्र गत्वा सर्वान् छात्रान् शिक्षकान् च मेलितुं शक्नुवन्ति। अहं कक्षानन्तरं विवरणानि प्रेषयिष्यामि। January 24th to January 26th, there is a retreat in Coimbatore, Arsha Seva Kendram retreat. It's just a nice way to meet everybody. It's optional, you don't have to go, but it would be nice if you can go. I will send the details after the class. In Anakati also. Punaha vadatu mahodaya. In Anakati also. Anakati ashram. Astu. अस्तु अस्तु। वयं समासस्य विषये किञ्चित् विषयम् अधीतवन्तः। अद्य अग्रे सरामः। तस्मात् पूर्वं प्रश्नाः सन्देहाः सन्ति वा? अस्तु। हर्षा महोदय, वयं किं पठितवन्तः? That's what I'm vayam iti दिवसपर्यन्तं किमपि न अस्तु। पूर्वस्यां कक्षायां किं पठितवन्तः? एतावत् पर्यन्तं किं पठितवन्तः? समासस्य पदस्य अर्थं, पदस्य सामान्यवाक्यरूपेण अर्थं किं भवति इति वयं दृष्टवन्तः। चैत्रा महोदय, अन्यं किं दृष्टवन्तः वयं? संदर्भ अनुसारेण पदानां अर्थः वयं ज्ञातुं शक्यते। सत्यम्। एकं पदं दीयते चेत् तस्य वाक्यरूपेण अर्थम् अथवा तस्य अर्थं किं भवति इति
निर्धारितरूपेण वक्तुं न शक्नुमः। सन्दर्भस्य आवश्यकम् अस्ति। सन्दर्भानुसारम् अर्थं परिवर्तनं भवितुम् अर्हति। मधुमती महोदय, अन्यं किं दृष्टवन्तः वयम्? बहूनि उदाहरणं बहूनि उदाहरणानि दृष्टवन्तः। सत्यं सत्यं। अस्तु, अग्रे गच्छामः। काव्यकथा पठितवन्तः। किं हर्ष महोदय? काव्यकथा पठितवन्तः। सत्यं सत्यं। सत्यं, काव्यकथां पठितवन्तः। तत्र पदानां योजनं कृतवन्तः, पदविच्छेदमपि कृतवन्तः वयम्। उत्तमम्। अद्य किञ्चित् अग्रे सरामः। समासः इति तस्य पारिभाषिकरूपं किम् इति पश्यामः। टेक्निकल् टर्म्स् इति। हर्ष महोदय, कृपया पठतु। आम्, समसनं समासः। समसनं इत्युक्ते संग्रह संक्षेपणम्। किम् अवगच्छति भवती? संग्रह मीन्स् पदानां संग्रह। संग्रहः इत्युक्ते योजन। पदानां योजनम् इति समासः अथवा समसनम्। अग्रे पठतु। अनेकस्य पदस्य एकपदी भवनं समासः। अवगच्छति वा? आम्, अनेक पदस्य संग्रह एकपदं योजनम् इति समासः। इत्युक्ते किं? कति पदानि भवितुम् अर्हति समासे? 3 और मेनी और अनेक पद। पदद्वयं पदत्रयम् अनेकानि पदानि सर्वाणां योजनं कर्तुं शक्नुमः। समासे केवलं पदद्वयम् एव न, पदत्रयं चतुर्थं इत्यादि बहूनि पदानि भवितुम् अर्हति। एकः प्रश्नः अस्ति। यदि पदमस्ति सीतापतिः, तस्य अर्थः कः? सीतायाः पतिः। सीतायाः पतिः, सीतापतिः। सीतापतिः तस्य कति पदानि सन्ति? 2 सीतापति। न, सीतापतिः इत्यस्मिन् पदे सीतापतिः एकपदम् अस्ति। There is a padam called सीतापतिः. How many padas is it? How many words is सीतापतिः? सीता इत्युक्ते 2 वा? कथं? सीतापतिः कस्य नाम? रामस्य नाम। Sita is a pratipadikam, right? And pati is also, it's a form of Astu. I see. I see you are coming from that angle. Astu. Prathamam agre pathamah anantaram प्रश्नं पृच्छामि। अस्तु, अग्रे पठतु।
हर्ष महोदय। रामः लक्ष्मणः च हाँ। इत्युक्ते रामलक्ष्मणौ। सत्यम्। अत्र रामः लक्ष्मणः सन्ति स्तः तेषां योजनेन रामलक्ष्मणौ इति भवति। अत्र पश्यतु। अस्तु, अग्रे अन्यानि उदाहरणानि अपि पश्यामः। सीतायाः पतिः सीतापतिः। एतत् पठतु। रामः लक्ष्मणः भरतः शत्रुघ्नः च हाँ। भरतशत्रुघ्नाः। यथा वयम् उक्तवन्तः, समासे केवलं पदद्वयमेव न अनेकानि पदानि भवितुम् अर्हन्ति। अत्र पदचतुर्थम् अस्ति। अग्रे। समासः सुबन्तानां भवति न तु तिङन्तानाम्। तिङन्तानाम् अर्थः कः? समास इत्युक्ते सुबन्तपदं नामपदं न तु क्रियापदं। सत्यं। केवलं नामपदानां योजनद्वारा एव समासः भवति, न तु योजनद्वारा। अस्माकं पुस्तके समासः इति एकं पुस्तकम् अस्ति। सर्वे क्रीतवन्तः वा? आम्। तत्र उदाहरणद्वयं दीयन्ते यत्र क्रियापदम् उपयुज्यते समासे। तत्र अपि लिख्यते क्रियापदस्य उपयोगं कृत्वा समासानां प्रयोगं बहु न्यूनमस्ति, less than 1%. So more than 99.9% नामपदानां योजनमेव समासः. So for all practical purposes we can take समासः सुबन्तानां भवति एव। अग्रे पठतु। समासः युगपत् द्वयोः सुबन्तयोः भवति। युगपत् इत्युक्ते योजनं। योजनं वा? युग मीन्स अस्तु, योजनम् इति स्वीकर्तुं शक्नुमः। अस्तु, द्वयोः सुबन्तयोः भवति इत्युक्ते किम्? मीन्स टु नामपदं द्वयोः नामपदं अस्ति तत्र, न तु क्रियापदम् और and सुबन्तं। तत् सत्यं, परन्तु अत्र अन्यं विषयं सूचयति अस्मिन् वाक्ये। एतत् वाक्ये तु भवती यथा उक्तं तत् सत्यम्। अत्र किञ्चित् अन्यं बोधयति। अत्र कोऽपि वक्तुं शक्नोति वा? अत्र वाक्यं किं सूचयति? द्वयोः पदस्य योजनं कृत्वा अनन्तरं एकमपि पदं योजनं कृत्वा स्टेप् वैस्। उत्तमं। यदि वयं त्रीणि पदानि योजनं कर्तुम् इच्छामः चेत् त्रयाणां पदानाम् एकवारमेव योजनं न। प्रथमं पदद्वयस्य योजनं करणीयं। पदद्वयस्य योजनं द्वारा नूतनं पदम् आगच्छति। नूतनं पदं तृतीयपदं मिलित्वा एकम् अन्यं नूतनं पदं
karaniyam. So 2 padas at a time should be done. Samasa of 2 padas at a time. So if there are 4 padas, we don't do the samasa or the yojana of all 4 padas at a time. We do 2 at a time. So when we do 2 at a time, the first 2, there is a new pada. So that and the third, and then there is a new pada, that and the fourth, and so on. So atra विकल्पः अस्ति द्वन्द्वसमासः इति एकः समासानां प्रभेदः अस्ति तत्र सर्वाणां पदानाम् एकवारमेव योजनं कर्तुं शक्नुमः सो ऐ विल् उदाहरणं दर्शयामि अत्र उदाहरणं पठतु हर्ष महोदय सीतापत्यागमनं सीतायाः एकक्षणं सीतापत्यागमनम् इति एकं पदमस्ति तत्र कति पदानि सन्ति सीता सीता अस्ति पति पति इति द्वितीयं पदमस्ति आगमनम् इति तृतीयं पदमस्ति प्रथमं सीतायाः पति सीतापतिः इति करणीयम् अनन्तरं सीतापतेः आगमनं सीतापत्यागमनम् इति करणीयम् सीतापति आगमनम् इति पदत्रयमस्ति प्रथमं सीतापतिः इति करोतु तस्य सीतापतेः आगमनं सीतापत्यागमनम् इति अस्ति अवगतम् परन्तु यदि एतत् उदाहरणं पश्यामः चेत् रामः लक्ष्मणः भरतः शत्रुघ्नः च एतत् द्वन्द्वसमासः इति समासप्रभेदः अस्ति देयर इज अ टाइप ऑफ samasa called dvandva samasa in this type of samasa we do the yojana of all the padas at once in all the other situations we do the yojana 2 at a time so dvandva samase tu eka yugapat sarvanam padanam yojanam kartum shaknumah. So that is an exception. We will look at Dvandva Samasa in the next class. Avagatam? Prashnaः सन्ति वा? इदानीं कानिचन पारिभाषिकपदानि पश्यामः. पारिभाषिकपदम् इत्युक्ते definitions definition or technical term सत्यम् उत्तमम् हर्ष क्षम्यतां चैत्रा महोदय कृपया पठतु समस्तपदं बहूनां पदानां योजनेन यत् पदं लभ्यते तत् समस्तपदम् यत् अत्र यत् क्षम्यतां सुलभमेव किल अवगतम् उदाहरणानि अत्र सन्ति पठतु एकवारं रामलक्ष्मणौ सीतापतिः दशरथपुत्रः नरसिंहः कार्यकुशलः लक्ष्मणभरतशत्रुघ्नाः अत्र बहूनां पदानां योजनं कुर्मः करणं चेत् नूतनम् एकं पदं भवति तस्य नाम समस्तपदम् सो अत्र राम लक्ष्मण इति पदद्वयमस्ति तेषां योजनेन रामलक्ष्मणौ इति एकं नूतनं पदम् आगच्छति आविर्भवति तस्य नाम समस्तपदम् इति अस्ति
अग्रे पूर्वपदम् समस्तपदे समासे पूर्वत्र श्रूयमाणं पदं पूर्वपदम् उदाहरणं वदतु अत्र दृष्ट्वा अत्र पूर्वत्र श्रूयमाणं पदं Hmm. रामलक्ष्मणौ सो अत्र रामः पूर्वपदम् अत्र सीता दशरथ अत्र नर कार्य अत्र प्रथमं लक्ष्मणः तदनन्तरं लक्ष्मण भरतः अस्तु अत्र भवती उक्तवती दशरथ इति उक्तवती अत्र रामः इति उक्तवती दशरथ वा दशरथः वा राम वा रामः अत्र समासे राम रामः रामलक्ष्मणौ रामः च लक्ष्मणः च दशरथस्य पुत्रः किन्तु नाट् वेरि श्योर् महोदय अस्तु मधुमती महोदय किमपि वक्तुम् इच्छति वा दशरथस्य पुत्रः इति अहं दट् इस् ट्रू परन्तु प्रश्नः अस्ति एतानाम् उदाहरणानां पूर्वपदं किम् अस्ति इन् आल् दीस् उदाहरणास् वाट् इस् द पूर्वपदम् So Mahodaya said, here she said Ramaha, here she said Dasharatha, she didn't say Dasharatha. So my question is why? Mahalakshmi Mahodaya. नमस्कारः राम अस्ति रामः नास्ति राम प्रातिपदिकम् अस्ति न राम उत्तरमस्ति राम सीता दशरथ नर कार्य लक्ष्मण लक्ष्मण एवं सत्यं धन्यवादः So किम् अवगन्तुं शक्नुमः पदानां यथा वयं योजनं कुर्मः तत्र प्रातिपदिकम् उपयुज्य योजनं कुर्मः न तु विग्रहरूपं विभक्तिरूपम् उपयुज्य कुर्मः So we don't add to form Rama Lakshmanau, we don't do Ramaha Lakshmanaha. So we take the Pratipadikam of Ramaha, which is Rama, and then the Pratipadikam of Lakshmanaha, which is Lakshmana, and then do the Yojana to form the new Pada. So Rama Lakshmana. Ataha Purvapadam ityukte kevalam Pratipadikam Pade Prathamam यत् किम् अपि वयं शृणुमः तस्य प्रातिपदिकरूपम् इत्यस्य एव पूर्वपदम् इत्युच्यते अवगतं चैत्र महोदय आं महोदय अग्रे पठतु कृपया उत्तरपदं समस्तपदे समासे उत्तरत्र अन्तिमे श्रूयमाणं पदम् उत्तरपदम् So लक्ष्मणौ इति अहं चिन्तयामि लक्ष्मणौ पतिः पुत्रः सिंहः कुशलः अत्र प्रथमं भरत तदनन्तरं भरत शत्रुघ्नाः इति अहं चिन्तयामि
अस्तु, अन्य कोऽपि वक्तुम् इच्छति वा? उत्तरपदे अपि केवलं प्रातिपदिकं स्वीकरणीयम्। अतः लक्ष्मण, पति, पुत्र, सिंह, कुशल, शत्रुघ्न इति उत्तरपदानि। विभक्तिरूपं विना केवलं प्रातिपदिकं यत् अस्ति, पदस्य अन्ते यत्किमपि पदं प्रातिपदिकरूपम् अस्ति तदेव उत्तरपदम् इत्युच्यते. So what you are saying makes sense, parantu atra these are the technical definitions of each of these. So that is why we only consider Lakshmana, Pati, Putra ityadi. अस्तु महोदय। अनन्तरम् एकम् अन्यं विषयम् अस्ति। अत्र लक्ष्मण, भरत, शत्रुघ्नः, दिस् इस् ए द्वन्द्व समास उदाहरण. So we don't do two at a time. In the Dvandva Samasa, we do all of them together. So, Purvapadam is only Lakshmana, Uttarapadam is always Shatrughna. So, we don't do Lakshmana Bharata first and then Lakshmana Bharata plus Shatrughna. So, this is that exception that I was telling about. This is a Dvandva Samasa. Ataha Sarvanam Yojanam Ekavarameva Karani. Agre Pashyama, Chinta Nasti. अवगतं सर्वेभ्यः? Why not Bharata Shatrughna as Uttarapadam? Because these are three different individuals, right? Lakshmana is different person, Bharata is a different person, and Shatrughna is a different person. So we are doing the yojana of three different padas. That is why Shatrughna is the Uttarapadam. धन्यवाद। अग्रे पठतु चैत्र महोदय। समस्तपदस्य पूर्वपदम् उत्तरपदं च प्रातिपदिकरूपेण स्थितं भवति, ततः समस्तात् पदात् विभक्तिः योजनीया। किम् अवगतम् अत्र? अत्र प्रातिपदिकरूपेण एव वयम् अत्र दृष्टवन्तः राम, सीता, दशरथ, नर, कार्य, लक्ष्मण, and similarly उत्तरपदम्. So अतः केवल प्रातिपदिकम् एवं अत्र yeah, so we just basically take only the pratipadika rupani and we do the samasa. द्वितीयस्य वाक्यस्य अर्थः कः? समस्तात् पदात् विभक्तिः योजनीया। समस्तात् पदात् विभक्तिः। So I guess here again maybe the sandarbha anusarena, like whether it is Rama, Lakshmana, or like Dasharatha Putraha, so it could be Dasharatha Putrasyapi, depending on the context. I'm just guessing, Mahodaya, I mean. You are almost there, almost there. Anya kopi vaktum ichchati va? नूतन प्रातिपदिकं भवति समासानन्तरं नूतनं पदं तस्य पदस्य प्रातिपदिकं स्वीकृत्य विभक्तिः योजनीया। उत्तमम्। अत्र पश्यन्तु, दशरथ पूर्वपदं, पुत्र उत्तरपदं. So far so good. So when we do the yojana, it is Dasharatha Putra. So there is a new pada called Dasharatha Putra. But is this a pada or is this a pratipadikam? तत्र प्रातिपदिकमेव। अत्र केवलं प्रातिपदिकम् अस्ति। अकारान्त पुल्लिङ्ग दशरथपुत्र
इति प्रातिपदिकम् अस्ति. सो प्रातिपदिकस्य वयम् उपयोगं कर्तुं न शक्नुमः, तस्य किमपि विभक्तिः योजनीया एव. So that is what this is saying. So if you want to take the prathama vibhakti form, we add the sup. So Dasharatha putraha iti. And if you want to do dvitiya with the dvitiya vibhakti, Dasharatha putram ekavachane, Dasharatha putrena, Dasharatha putraya ityadi. So पूर्वपदम is a प्रातिपदिकम, उत्तरपदम is a प्रातिपदिकम. द्वयोः योजनेन नूतन रूपं किमपि आगच्छति, तदपि प्रातिपदिकरूपेण एव भवति. यथा वयम् अन्येषां पदानां कृते विभक्तिं योजयामः, अत्रापि नूतनं पदं प्रातिपदिकरूपेण अस्ति चेत् तस्यापि विभक्तिं योजनीयम्. अवगतं? स्पष्टं? So take pratipadika, join them, and then add the vibhakti at the end. मधुमती महोदय, एतत् पठतु. पारिभाषिकपदानि विग्रहवाक्यं समासस्य अर्थं बोधयितुं यत् वाक्यम् उच्यते तत्. समासस्य अर्थं बोधयितुं यत् वाक्यम् उच्यते तत्. अर्थः कः? वाक्यस्य अर्थः यत् यत् अर्थं समासस्य अनन्तरं वयं अवगमनार्थं. what we understand तत् वाक्यं विग्रहवाक्यम्. अत्र पश्यन्तु, वयं पूर्वस्यां कक्षायां वाक्यरूपेण अर्थान् दृष्टवन्तः. उदाहरणार्थं सीतारामलक्ष्मणः, सीता च रामः च इत्यादि, देवालयः, देवस्यालयः, अधर्मः, यः न धर्मः. सो एतानि सर्वाणि विग्रहवाक्यानि न, सामान्य वाक्यानि अथवा लौकिकवाक्यानि. So we studied so far in the previous class some vakya that we knew based on our existing knowledge how to say. For example, Pitambaraha. So we said yasya ambaram pitavarnam asti saha pitambaraha iti. Based on whatever knowledge we had, that is the vakya rupam of this pada that we gave. So this is correct. Nothing wrong with this. Parantu atra vayam paribhashika padam pashyamah. So we are learning what is the technical usage of the different concepts in a samasa. So the way we construct this vakya rupam in the previous class, Pitambaraha yasya ambaram pitavarnam asti, this is normally how we understand. But Vigraha Vakyam has its own style of writing. So it is very similar to this only, but it has its own style. So that is what we are going to see. So Samanya Vakyam api samasasya artham bodhayati, Vigraha Vakyam api samasasya artham bodhayati. Parantu Vigraha Vakyasya kimapi निर्धारित रूपम अस्ति.
tat atra pashyamah. Avagatam? Is that clear? So prior to last class, we didn't know the concept of a samasa. So we just said whatever form of vakya we could think of. Now we are going to learn the Samskrita way of doing the vakya rupam. It is very similar, but it has a certain format. That is what we are going to see. Udaharani patatu. रामलक्ष्मणौ रामः च लक्ष्मणः च सो साधारणतया यदि वयं रामलक्ष्मणौ इति पदं पश्यामः तत्र वयं प्रायः रामः लक्ष्मणः च इति वदामः. राइट, नॉर्मली वी से रामः लक्ष्मणः च, परंतु विग्रहवाक्ये तु रामः च लक्ष्मणः च इति वक्तव्यम्. अग्रे सीतापतिः सीतायाः पतिः. Normal vakya also we say the same thing. दशरथपुत्रः दशरथस्य पुत्रः. नरसिंहः सिंहः इव नरः. सिंहः इव नरः. अत्र पश्यन्तु, second and third pada we took the vibhakti form of the पूर्वपदं. सीतायाः पतिः दशरथस्य पुत्रः. पूर्वपदस्य षष्ठी विभक्तिरूपम् अत्र पूर्वपदस्य अस्ति, परन्तु अत्र पश्यन्तु नरसिंहः सिंहः इव नरः. अत्र वाक्ये विग्रहवाक्ये उत्तरपदं प्रथमम् आगच्छति. सिंहः इव नरः. अतः विग्रहवाक्ये सर्वदा पूर्वपदमेव प्रथमम् आगमनीयम् इति न, उत्तरपदम् अपि प्रथमं वक्तुं शक्नुमः. अवगतम्? So far so good. कार्यकुशलः कार्ये कुशलः. उपकृष्णं कृष्णस्य समीपे. अत्र पश्यन्तु, कृष्णस्य कृष्ण अत्र पूर्वपदं किम्, उत्तरपदं किम्? पूर्वपदं कृष्ण उत्तरपदम्. उप पूर्वपदमस्ति, कृष्ण इति उत्तरपदमस्ति, परन्तु विग्रहवाक्ये पूर्वपदं न दृश्यते. एकं नूतनं पदस्य योजनमस्ति. अत्र समीपम् इति नूतनं पदमस्ति, तस्य योजनमस्ति विग्रहवाक्ये. कृष्णस्य समीपं, न तु कृष्णस्य उपम. सो वी डोंट से कृष्णस्य उपम, वी से कृष्णस्य समीपम. सो दिस इज a certain type of vigrahavakyam. पुस्तकहस्तः पुस्तकं हस्ते यस्य सः. So sadharanataya, if we didn't know this particular form of writing, this style of writing a vigraha vakya, if I just told you pustaka hastaha as a padam and asked you to give me the vakya rupam, how would you have given me? यः हस्ते पुस्तकम् अस्ति सः. यस्य हस्ते पुस्तकमस्ति, यस्य हस्ते पुस्तकमस्ति सः पुस्तकहस्तः इति साधारणरूपम् अस्ति, साधारणवाक्यरूपम् अस्ति. परन्तु विग्रहवाक्ये तु तस्य शैली किञ्चित् भिन्ना अस्ति. सो यस्य सः, येन सः, यया सा, एतत् सर्वम् अन्तिमे दृश्यते. So we don't write yasya haste pustakam asti saha, so that asti becomes avagraha. Asti becomes, it gets removed.
and then yasya saha, yena saha, yaya sa, ityadi, it comes at the end. So that is the shaili of writing a Vigraha Vakyam. Both forms are correct. Yasya haste pustakam asti saha pustaka hastaha. It is perfectly valid form of giving the artha in a Vakya form for pustaka hasta. Parantu yadi Vigraha Vakyam vaktum ichhamaha tada yesha shaili iti asti. पुस्तकं हस्ते यस्य सः शनैः शनैः येषां शैलीं अवगच्छामः. So far so good. प्रश्नाः सन्देहाः सन्ति वा? अस्तु. यस्य हस्ते पुस्तकमस्ति सः इति सामान्य अथवा लौकिकवाक्यमस्ति. पुस्तकं हस्ते यस्य सः इति विग्रहवाक्यरूपम् अस्ति. अधर्मः न धर्मः इति विग्रहवाक्यरूपम् अस्ति. सामान्यः सामान्य अथवा लौकिकवाक्यरूपं किम् अस्ति? धर्मस्य विरोधः. धर्मस्य विरोधः अथवा यः न धर्मः अस्ति सः अधर्मः. धर्मस्य विरोधः, यः न धर्मः, एतत् सर्वं सामान्यरूपम् अस्ति. परन्तु विग्रहवाक्ये तु न धर्मः इति वक्तव्यं, न लेखनीयम्. अत्र कानिचन उदाहरणानि सन्ति, अभ्यासं कुर्मः. पदं दीयते, पदस्य सामान्यवाक्यम् अथवा लौकिकवाक्यरूपं वदतु, विग्रहवाक्यमपि वक्तुं प्रयत्नं करोतु. शनैः शनैः जानीमः विग्रहवाक्यं कथं निर्माणं करणीयम् इति. रोहिणी महोदय. नमस्ते महोदय. नमस्ते. कुन्ती पुत्रः. कुन्त्याः पुत्रः. कुन्त्याः पुत्रः, सत्यं. कुन्त्याः पुत्रः, एतत्तु सामान्यवाक्यरूपम् अस्ति. विग्रहवाक्यं जानाति वा? गेस् करोतु, गेस् एव. यः कुन्त्याः पुत्रः सः. परन्तु अत्र सुलभम् अस्ति. कुन्त्याः पुत्रः एव विग्रहवाक्यरूपमपि अस्ति. Why this is so? We will learn slowly. As we learn each type of samasa, we learn why it has to be this way and not some other way. अत्र केवलं लौकिकवाक्यरूपं विग्रहवाक्यं द्वयोः भिन्नत्वं किम् अस्ति, प्रथमं लौकिकरूपेण किं कथं लेखनीयम् इति जानीमः चेत् तदनन्तरं विग्रहवाक्यं लेखनीयं सुलभं भवति. So if we, for example, if we encounter pustakam haste yasya saha, it is not a normal style of saying Samskrita Vakyam, right? We don't normally say when we talk or when we write, we don't normally say pustakam haste yasya saha. So this is where we get confused when we have to write a Vigraha Vakyam. That is why we are spending some time on learning what is the Samanya or a Laukika Vakyam. So if you are able to construct the Samanya form, it is easier to do the Vigraha form based on this, because the Samanya form will help you understand the artha of the padam very easily. Then this is just a technical, it's like a formula. So you have to fit it into this formula. So that is why we are doing this abhyasa. Rukmini Mahoday. नीलमेघः
नीलः आङ्ग्लभाषया किम् अस्ति? dark cloud or a black Meg. cloud. cloud, yes. Ah. नीलः मेघः नीलः मेघः साधारणतया कथं वदामः? प्रायः नीलवर्णः मेघः इति I'm guessing. So if I were to say this artha in a vakya form, I would say Neelavarnah Megha. Vigraha Rupam Asti Neelaha Megha. Both are correct, nothing wrong. I think this way, but if we have to write Vigraha Vakya, it is this form. Mahalakshmi Mahode. Yes, sir. Namaste. Namaste. Pitambaram. Pitambaraha. Pitambaraha. It will be Pita Ambara. Pitaha Ambaraha. Or it can be Vishnumurti iti swikarotu. Hello. Krishnasya. We are talking about Krishna or Vishnu here. Samanya arthaha kim? Pitaha Ambaram Yasya Saha Vishnu. That is the Vigraha Vakya, Satyam. Normal Vakya form, how will you think about it? Pitaha Ambara. No. Not talking about Ambara here. Varna, Pita Varnaha. It can come like that, sir. Pita Varnaha. Pita Varnaha Ambara. Pita Varnaha Ambaraha. We are talking about the Ambara. Yeah. Giving you the Krishnasya Varna or Vishnusya Varna Pitambaraha. It is not Vishnoha Ambara, Vishnoha Varnaha. Vishnu's color is not Pita. Krishnasya Varna. Krishnasya Varnaha na. Krishna is not Pita colored. Pita is yellow, right? Krishna or Vishnu is not yellow colored. So what is the meaning of that pada? Pitambaraha ityukte kim? Tasya artha kaha? I mean, sir, it is yellow. No. Pitambaraha, that whole pada, what is the meaning of that? Okay. That the color of a person. Of a color of a person, ba? Sir, a little confused. Sorry. Chinta nasti. Kopi prayatnam karotu. The color of the vastra. Yasya vastrasya Varnaha. Yasya pita varnasya pita varnasya vastram dharayati saha. Yaha pita varna vastram dharati saha pita. Yes, sorry. Dharati saha. So one who wears a yellow colored dress, that person is Pitambaraha. So that is why I'm trying to help you do the Samanya Artha first. Then you'll understand the Samasa's meaning. Otherwise, if you don't do it that way, we'll say whatever Vigraha Vakya we want without understanding the actual Pada's Artha. So why should we know the Pada Artha? Why is it important? Understand the meaning. Related to the situation. I mean the context. Otherwise, Shloka or the Vakya becomes meaningless. We won't understand that. Right. Is everybody following the idea behind this abhyasa? Is that confusing? Yes. No. Idanim vadatu Mahalakshmi Mahode Pitambaraha Samanya Artham vadatu. Samanya Artha Pita Vastram Yasya Saha. Yasya Ambaram Pita Varnam Asti Saha Pitambaraha.
whose cloth is yellow colored, that person is called Pitambaraha. So that is the literal translation in English. Whose cloth or clothes are yellow colored, that person is called Pitambaraha. Pitam ambaram yasya saha, that is the Vigraha Vakya. That is correct. That is good. But if you don't know what this means, then you Yes. say that person's color is Pitam. But that is, we are not talking about the person's color. That is why this is important to know the common meaning. Without that, we'll make all these kinds of mistakes. Sorry. No. We are all learning here. Chinta nasti. Sharada Mahoday. यस्य पतिः पशूनां पतिः पशूनां पतिः कस्य नाम अस्ति? पशूनां पतिः शिवः। शिवः। किमर्थं तस्य नाम पशुपतिः अस्ति? पशु अत्र पशु इत्युक्ते कः? पशूनां पतिः पशुपतिः। That is true. What is Pashu? Why is he called Pashupati? Why is Shiva called Pashupati? Who is the Pashu? Jiva. Why is a Jiva Pashu? Jiva Pashu. कोऽपि जानाति वा? Pashyati iti pashuhu. So every living thing is considered a pashu in this context. Pashyati iti pashu va? No. Yasya pasham asti. One who is tied with a pasha. Pasha is that whatever is tied to the animals and they drag, right? That is a pashu. Okay. So what is the pashu by which we are all tied? Yaha pasha tadyati pashuhu. So what is the pasham that we are tied with? Maya. No, because of Maya. Maya is the cause. Asha. What is the pasham? Asha icha. The samsara. Samsara, no chet, kama, krodha, lobha, moha, mada, matsaryam, all of these. We are all tied by those things. So we can't escape those things. So that is why we are all pashu. So the pashu is not just cattle. Anybody who cannot overcome all these passions, all these kama, krodha, lobha, shadripu, we are all pashus. So our pati ityukte Swami. So our Swami is Pashupati Shiva. So he is the one who can break that. That is why he is called Pashupati. Pashunam Patihi, Pashupatihi. Samanya Rupameva Vigraha Rupamapi Asti. Atra vayam yata gata kakshayam drushtavantaha Pashoho Patihi api vaktum shaknumaha. Right? एकवचन रूपमपि स्वीकृत्य पशोः पतिः इति अपि पशुपतिः। द्विवचने किं भवति? टु पशुस्, उकारान्तपदम्। गुरोः पशोः नाम सत्यं। पशोः पतिः पशूनां पतिः सर्वं पशुपतिः एव। कथं जानीमः? एकवचनं वा द्विवचनं वा बहुवचनं वा इति सन्दर्भात्। गोमती महोदय। कृष्णः
च अर्जुनः च सत्यम् अत्र कृष्णः एकः व्यक्तिः अस्ति अर्जुनः एकः व्यक्तिः अस्ति अर्जुनः एकः सत्यं साधारणतया वयं कृष्णः अर्जुनः च इति वदामः विग्रहवाक्ये तु कृष्णः च अर्जुनः च इति अस्ति अत्र च इत्यस्य द्विवारं उपयोगं करणीयम् रामु महोदय संस्कृत सेवा संस्कृतस्य सेवा संस्कृतस्य सेवा सत्यं साधारणरूपं विग्रहरूपं सामान्यमेव उत्तमम् अग्रे हर्ष महोदय भारतदेशः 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 भारतस्य देशः भारतस्य देशः वा भारतः देशः आङ्ग्लभाषायां किम् अस्ति अर्थः तत्र व्हाट इज द मीनिंग इन आङ्ग्लभाषा भारतदेश is a country Bharat so Bharatah deshah country by name Bharat can we say that yes we can say deshasya nama Bharat यस्य देशस्य नाम भारत अस्ति सः भारतदेशः सत्यम् उत्तमं नो चेत् सुलभतया वक्तुम् इच्छामः चेत् भारतं नाम देशः भारतं नाम देशः भारत इति नपुंसकलिङ्गं पदमस्ति अतः भारतं नाम देशः सो इफ यू वांट टू यूज भारत is a Hindi रूपम संस्कृत रूपम is भारतम so भारतम नाम देशः तस्य विग्रह रूपम अस्ति भारतम इति देशः so iti is the usage in the vigraha form चैत्र महोदय असत्यं यः सत्यं न सत्यं नपुंसकलिङ्गं पदम् यत् सत्यं न अधर्मः तत्र वयं विग्रहरूपं दृष्टवन्तः अधर्मः सो न सत्यं न सत्यं न सत्यम् उत्तमम् यत् सत्यं नास्ति तत् असत्यं न सत्यम् इति विग्रहरूपं मधुमती महोदय किञ्चित् कठिनम् अस्ति एतत् पदम् मधुमती महोदय अस्ति वा अस्तु रोहिणी महोदय अधीतशास्त्रः अधीतः शास्त्रः अधीत इत्युक्ते किम् बियॉन्ड न न न कोऽपि understood that which has been understood or learned अध्ययनं कृतः अध्ययनं यस्य अध्ययनम् अभवत् सः अधीतः इदानीं प्रयत्नं करोतु अधीतशास्त्रः what will it be आङ्ग्लभाषायां प्रथमं वदतु यः शास्त्रः अध्ययनं say it in a proper form Angla in English or Sanskritam the one who has
is well versed in Shastra Adhyayana. So is it talking about the Shastra or is it talking about a person? No, Shastra. Adita Shastra. Isn't it? So that which is well known. Astu, that is one way, Satyam. Is Shastra, no? That Shastra which is well understood. Okay. Atsmin Sandarbhe, it is talking about a person. We don't have the Sandarbha. So what you said is possible. If we take it as a person, as referring to a person, how would you say it? Angla Bhashayam vadatu, chinta nasti. So that which is well, Shastram well versed by the person. Punah vadatu. The Shastram that is well versed by the person. That person who has understood a Shastra very well. Satyam. Idanim Samskrute vadatu. Yaha Shastra Jnanam Aditava. Samyak Rupena Aditaha. Astu. Atra अस्ति पत्र पश्यतु येन शास्त्रम् अधीतम् अस्ति सः by whom the shastra has been understood, he is called a adhita shastra. So in this sandarbha, if we are talking about a person and not the shastram itself, so by the person who understood the shastra, that person is called adhita shastra. Samanya rupam asti yena shastram adhitam asti saha vigraha rupam asti adhitam shastram yena saha. So as I said before, the asti is removed and then the yad and tad rupam is added at the end, and then the other padas are placed previously. So that is the shaili of writing Vigraha Vakyam. So when we learn about this particular type of samasa, we will see more udaharanani and why it is written this way, and we'll do a lot more abhyasa. This is just to give you a flavor of what a Vigraha Vakyam looks like. Oh, I was not sharing my screen. Kshamyatam. Idanim drushyate va? येन शास्त्रम् अधीतम् अस्ति सः अधीतशास्त्रः विग्रहरूपम् अस्ति अधीतं शास्त्रं येन सह. अत्र अस्ति इत्यस्य पदस्य अत्र न दृश्यते, पदं न दृश्यते. येन यत् पदस्य रूपम् अस्ति सः तत् पदस्य रूपम् अस्ति. So येन सह, so the yad and tad, even here yad and tad, this is shashti vibhakti prathama vibhakti, this is tritiya vibhakti prathama vibhakti. So the yad and tad pada rupam in the appropriate vibhakti is placed at the end and the other padas are added in front. So that is the shaili of writing a Vigraha Vakyam for this type of samasa. For a Dvandva samasa, we have to keep adding cha. So if we had Yudhishthira also, Krishnaha cha, Arjunaha cha, Yudhishthiraha cha, and then if there was Bhima and Bhimaha cha, Nakulaha cha, Sahadevaha cha. So you keep adding cha, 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 cha in between. So that is the shaili of writing a Dvandva samasa. So each samasa has a different shaili of writing the Vigraha Vakyam. We'll see that shaili as we study each samasa. So far so good? Everybody with me? Prashna, Sandeha, Santi va? Shastra
Adita Sastra, it can refer to the Shastra also, no? Correct. Correct. It can refer to Shastra also. I didn't give you the context. So in this context, it is talking about a person. But normally it could talk about the Shastra also. Satya. Parantu Shastra Napumsakalingam padam asti va? In that case, it would be Adita Shastram. Right. So, correct. So that is why I asked if Shastra is a Napumsakalinga or Pullinga. Shastra is a Napumsakalinga. So, Adhita Shastraha iti asti. So, it cannot refer to the Shastra. It can only refer to the person. Dhanyawad. Rohini Mahoday, avagatam? Mहोदय. Astu. Vadatu. महोदय पुनरेकवारं can you show that slide? Slide va? एकनिमिषम्. If you are writing, I'll make it big. I'm going to share the slides. Yeah, I am. न दृश्यते. So it is important to know the linga of the padam also. That will help us determine if it is talking about the Shastra itself or the person. Astu. Kshamyatam Mahoday, I have to go. Astu, chinta nasti. Agrima saptahe pashyamah. Dhanyawad. Astu. Atra kinchit avadheya visheshanani vishayani santi. Kasya kramaha? Madhumati Mahoday. Bhavati Pathatu. समासः अवधेयं. Avadheyam ityukte kim? न जानाति. Kopi vadatu? Practice. Understanding. To be known, to be understood. To be born in mind. To be born in mind. No, not like that. Caution, please pay attention, important, like that. So this is, please pay attention here. Prithak lekhanam doshaha. So atra pashyatu, društva vadatu kim avagacchati bhavati. Rama Lakshmanau. It has to be a single word. Ekapadam. Atra space na datavyam. Rama, Lakshmano, Sita, Harihi, atra space asti. This is wrong. In our bhasha, Hindi, Telugu, Kannada, ityadi, we normally put a space, even though it is Rama, Lakshmano. If you look at any book that has shlokas and all that, some of them, they put space. So in Sanskrita, this becomes incorrect. So, Pruthak Lekhanam Doshaha. पठन् सुलभार्थम् इत्यस्य प्रयोगं कर्तुं शक्नुमः. पठन सुलभार्थं dash hyphen hyphen इत्यस्य प्रयोगं कर्तुं शक्नुमः. So Rama dash Lakshmano evam lekhitum shaknumaha. So you will see these types of usages many times. I have also used it in my slides just to differentiate, just to make it easy to read. So this is not technically Sanskritam, but if you see something like this, it means there are two padas and this has been put for clarity in reading. So you can put a dash, but don't put a space. That is what this point is trying to say. Anantaram Rukmini Mahoday Pathatu. पूर्वपदम् उत्तरपदं च प्रातिपदिकरूपेण स्थितं भवति, परन्तु समस्तपदस्य विभक्तिरूपं भवति. इत्युक्ते अवगतं महोदय. पूर्वपदस्य उत्तरपदस्य च प्रातिपदिकरूपं
प्रातिपदिकरूपौ स्वीकृतौ, परन्तु समस्तपदस्य विषये विभक्तिरूपं अथवा प्रथमा विभक्तिः, द्वितीया विभक्तिः इति दृष्टम्। सत्यं। समस्तपदनिर्माणे पूर्वपदस्य प्रातिपदिकरूपम् उत्तरपदस्य प्रातिपदिकरूपं स्वीकरणीयम्। तौ योजनं करणीयं, तेषां तयोः योजनं करणीयं। तत्र नूतनपदस्यापि प्रातिपदिकरूपम् उद्भवति, तस्य प्रातिपदिकरूपेण उपयोगं न कर्तुं शक्नुमः, तस्य विभक्तिरूपम् एव उपयोगं करणीयम्। महालक्ष्मी महोदय। समासे सन्धिकार्यम् अवश्यं करणीयम्। किमर्थं? वै? समासे सन्धि अस्ति तत् means you can join. Means I don't know to tell in Sanskrit. So unless you join a word, then you cannot do, because to make it a one word, that is one. कोऽपि अन्ये वक्तुं So sandhi शक्नोति is वा? 100% required. सत्यम्। एकः श्लोकः अस्ति, कोऽपि स्मरति वा? सन्देहे नित्यत्वविषये। एकपदे नित्यं, धातु उपसर्गयोः समासे नित्यं, वाक्ये तु विवक्षाम् अपेक्षते। उत्तमम् उत्तमम्। संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। यदि एकपदम् अस्ति, सर्वदा सन्धिकार्यं करणीयं, धातु उपसर्गः अस्ति तत्रापि सन्धिकार्यं करणीयं, समासः अस्ति तत्रापि सन्धिकार्यं करणीयं। केवलं वाक्यम् अस्ति चेत् तत्र सन्धिकार्यं वक्तारः इच्छा अनुसारेण सन्धि कर्तुं शक्नुमः न शक्नुमः. It depends on how we want to say in a vakya. In all other cases, in a ekapada, when there is a dhatu and upasarga and when there is a samasa, we have to do the sandhi always. It's a must. So atra sitapatyagamanam asti. Atra sitapati ekam padam asti, agamanam ekam padam asti. Tatra sandhikaryam karaniyam eva. अतः सीतापत्यागमनम् इति भवति। अवगतम्? शारदा महोदय कृपया पठतु। क्रम निश्चितः, परिवर्तयितुं न शक्यते। क्रम निश्चितः, it should be according to the order. क्रमे पशुपतिः पतिपशुः भिन्ने पदे, पशुपतिः पतिपशुः भिन्ने पदे, they both are different, they give different meaning. सत्यं सत्यं। साधारणतया संस्कृते पदानां किं वदामि, क्रमः किमपि भवेत् किल। वाक्ये वाक्ये तु we can put रामः वनं गतः, वनं रामः गतः, गतः रामं वनः इत्यादि। परन्तु समासे अत्र पदस्य क्रमः निश्चितमस्ति। So we can't reorder Pashu and Pati. Oh, there is a one pada called Pashu, another pada called Pati. So instead of Pashupati here, I want to say Pati Pashuhu. It's not possible. That's what it is saying.
गोमती महोदय। अस्तु महोदय। मध्ये अन्येषां पदानां योजनं न करणीयम्। इत्युक्ते यथा समस्तपदं वयं लेखनीयं तत्र पदानां योजनं मध्ये न करणीयम्। अर्थः भिन्नं भवति। सत्यं। पशुपतिः अत्र मध्ये पशुः पशुपति इति पदद्वयम् अस्ति। तयोः मध्ये किमपि अन्यं पदं न योजनीयम्। Those are all the points to pay attention to. That is what it is saying. Avagatam, so far so good. Prashnaः सन्देहः सन्ति वा? अत्र 15 निमिषानि सन्ति। वयम् अन्वयरचनाम् आरम्भं कुर्मः। अस्मिन् वर्गे रघुवंशस्य काव्यस्य कानिचन श्लोकान् स्वीकृत्य तेषाम् अन्वयरचना अस्ति। तत् वयं पठामः। अत्र द्वितीयसर्गे एकः श्लोकः अस्ति। तस्य प्रथमश्लोक द्वितीयसर्गे कोऽपि रघुवंशस्य कथा जानाति वा? वयं पठितवन्तः प्रायः लतावर्गे वा कुत्रापि, अहं न स्मरामि। रघुवंशं परिचयकक्षायां वा किमस्ति कथा किमस्ति? रघोः वंश रघोः वंश राजा कथा। किमस्ति कथा? क्रमः न स्मरामि महोदय। चिन्ता नास्ति। दिलीपः तस्य पुत्रः अजः then the 12th sarga is रामस्य कथा। सत्यं। दिलीपस्य कथा अपि पठितवन्तः किल? दिलीपस्य कथा, दिलीपः he had no children, so he and his wife. संस्कृत अभ्यासं कुर्मः इदानीं। संस्कृते प्रयत्नं करोतु। अभ्यासं। So दिलीपः पत्न्या सह वसिष्ठस्य आश्रमं गच्छति। किमर्थं गच्छति? किमर्थं सः पुत्र अभिलाषा विषये कारणार्थं तस्य पुत्राभिलाषा अस्ति। वसिष्ठः वदति। एकक्षणं रोहिणी महोदय, अग्रे किं भवति? दिलीपः पत्न्या सह वसिष्ठाश्रमं गच्छति, तदनन्तरं किं भवति? सः वसिष्ठात् पुत्र न लभ्यते इति कारणं पृच्छति। कारणं पृच्छति। सत्यं। वसिष्ठः अहं न स्मरामि महोदय। चैत्र महोदय, वसिष्ठः किम् उत्तरं ददाति? कस्मात् कारणात् दिलीपस्य पुत्रः न भवति इति? एकवारं सः कामधेनुः स्मरामि महोदय। अपमानं कृतवान्।
अपमानं कृतवान् सा शापं दत्तवती कथम् अपमानं कृतवान् कामधेनु सः कामधेनुं न दृष्टवान् प्रायशः इन्द्रं दृष्ट्वा सः पुनरागच्छति तस्मिन् समये सः कामधेनुं न नमस्कृतवान् अतः सा शापं दत्तवती गोमती महोदय कीदृशं शापं दत्तवती तस्य पुत्रभाग्यं नास्ति इति पुत्रभाग्यं नास्ति इति अहं चिन्तयामि सुलभं easy it's just practice of Sanskrit speaking अनन्तरं इदानीं वसिष्ठस्य आश्रमं गत्वा दिलीपः वसिष्ठः उक्तवान् वसिष्ठः दिलीपम् उक्तवान् कामधेनोः वत्सः नन्दिन्याः सेवां करोतु 21 दिनाङ्के उत्तमम् एकक्षणम् उत्तमं मधुमती महोदय अग्रे किं भवति If you don't remember, make up. This is all to practice Samskrita Sambhashanam. So make up whatever you want. That is fine. रुक्मिणी महोदय एकवारं तिष्ठतु मधुमती महोदय वदतु दिलीपः नन्दिन्याः सेवां श्रद्धां करोति स्म श्रद्धया करोति स्म उत्तमं केवलं दिलीपः करोति वा दिलीपः तस्य पत्न्या सह श्रद्धया नन्दिन्याः सेवां करोति उत्तमम् It is dual, no? No. पत्न्या सह करोति एव एकवचनमेव शारदा महोदय अनन्तरं किं भवति एकस्मिन् दिने दिलीपः नन्दिन्या सह वनं गतवान् प्रतिदिने वनं गन्तुं वनं गत्वा चरणार्थं वनं प्रतिदिनं वनं गतवान् एकस्मिन् दिने नन्दिनी एकगुहां समीपे गतवती गुहायाः समीपे गतवती तदनन्तरं एकक्षणं तिष्ठतु रुक्मिणी महोदय अग्रे किं भवति एकः सिंहः आगच्छति नन्दिनीं हन्तुम् इच्छति दिलीपः वदति कृपया नन्दिनीं न हिंसां करोतु सिंहः वदति एकक्षणं तिष्ठतु महालक्ष्मी महोदय किं भवति सिंहः किं वदति
सिंहः नन्दिन्यां किमपि वदतु, संस्कृते वदतु, भाषायाः long gaps after 2 years. चिन्ता नास्ति। रामु महोदय, किं वदति सिंहः? सिंहः वदति नन्दिनी मम अन्नः भक्षणम् अहं सोढुं न शक्यम्। उत्तमम्। तस्मार्थं अहं तस्य नन्दिनीं खादामि। नन्दिनीमेव खादामि। उत्तमं। रोहिणी महोदय, अनन्तरं किं भवति? दिलीपः उक्तवान् मम जीवनं त्यक्तुम् एव नन्दिनीं न हन्तुं न मारयतु। चैत्र महोदय, अनन्तरं किं भवति? दिलीपः so he offered himself. तदनन्तरं तत्र प्रायशः कामधेनु आगच्छति। न, सिंहं मारयितुं सः अग्रे आगच्छति दिलीपः। तस्मिन् काले एव तत्र I think it was Kamadhenu in guise of Simha. सत्यमेव, परन्तु तस्मात् पूर्वं किञ्चित् कथा अस्ति किल। दिलीपः सिंहं मारयितुं अग्रे आगच्छति, तदा तस्य किं भवति? रुक्मिणी महोदय, किं भवति दिलीपस्य? I think he offered himself. He lifts his Dilipah khadgam उत्थापितः but तस्य हस्तः स्तम्भितः। स्थगितः। तस्मात् पूर्वं दिलीपः उक्तवान् मम मां भक्षतु न नन्दिनीं। सिंहः कथयति भवान् महाराजः भवान् सर्वे जनान् पोषयति तव भवान् युवान् अस्ति युवः अस्ति कथं तस्य स्वजीवनं समर्पयति, त्यागं करोति इति वदति। दिलीपः उक्तवान् नन्दिनी अपि मम परिपालने अस्ति अद्य। अतः यदा भवान् नन्दिनीं खादति अहं मम शोकम् आगच्छति।
So, उत्तमम् उत्तमम् एवमेव चिन्तयतु किमपि कथां स्वीकृत्य किमपि विषयं स्वीकृत्य मनसि वाक्यं निर्मायतु स्वस्य मनसि एव वाक्यं वदतु तत् एवमेव वर्धनं भवति नो चेत् आङ्ग्लभाषायामेव वयं तिष्ठामः संस्कृते न आगन्तुं शक्नुमः अस्तु समयः अभवत् वयं मङ्गलश्लोकं कृत्वा समापयामः सर्वे म्यूट् मध्ये भवन्तु कृपया ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ